सत्यात्मन्तु यजमानस्य सन्तु सन्तु यजमानस्य कामाः कामाः यजमानस्य सन्तु सन्तु यजमानस्य कामाः यजमानस्य कामाः कामाः यजमानस्य कामाः कामाः इति कामाः अखिलांडकोटि ब्रह्मांडनायकस्य आदिवच्चान्तरहितस्य सृष्टिस्थितिलयकारकस्य पुराणपुरुषोत्तमस्य श्री राजराजेश्वरी देव्यै नमः। लक्षकुङ्कुमार्चन महोत्सवान्तत्वेन माध्यान्तिकसमये सामगानप्रिये सामगानमवधारय। अग्नहाया आहिभीतये गृणानो हव्यदातये निहोता आसक्षि परिहिषिक्ये स्वस्ति। अखिलांडकोटि ब्रह्मांडनायकस्य आदिमध्यान्तरहितस्य पुराणपुरुषोत्तमस्य सृष्टिस्थितिलयकारकस्य सिंहपुरी पट्टण नगरनायकस्य लक्षकुङ्कुमार्चन महोत्सवाङ्गत्वेन अधर्मणप्रिये अधर्मणमवधारय। देवी